श्रीमहालक्ष्मीस्तवः। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः। बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे। सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता। नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः। ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः। हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः। सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभिः मेहे मातर्देहि दर्शनं। कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः। बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे। सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता। नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः। ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः। हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः। सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभिः मेहे मातर्देहि दर्शनं। कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्।
इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स
पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्ति कातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्ति कातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासन्धो
त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति
स्तनन्धयेभिव मेहे मातर्देहि दर्शनम् कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभिव मेहे मातर्देहि दर्शनम् कृपां कुरु कृपासन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान्तिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः कुपुत्रः कुत्रचित् सन्ति
न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमः स्तोतुमीश्वरः। बुद्धेर्गोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिवर्चनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छया मयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसोपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यासि देवीं च सर्वासामपि सम्पदां। योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मान्ति कातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गता। नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः। ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः। हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः। सर्वज्ञाये सर्वदाये महालक्ष्म्ये नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभिः मेहे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीग्रहं तस्य न जहाति कदाचन।